शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। पराशरात्मकं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवत्पत्रं तपश्चक्रं प्राप्नुर्मानवाश्रुमम्। ओ धर्मः सर्वधर्माणां भवतः परमो मतः किं च तन्मन्यते जन्म संसारबन्धनात्। उवाच जगत्रयं देवदेवमनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषोत्तमः नित्यं भक्त्या पुरुषमव्ययं ध्यायं सुवर्णवस्यश्च यजमानस्यैव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं कुलं नित्यं सर्वदुःखादिको भवे ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतमहोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं समयेन मनसा परमं यो महद्वेदः परमं यो महत्त्वः परमं यो महत्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यक्तः यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युत्सये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रमेषु महाकवयापहं यानि नामानि गौणानि नित्यानि महात्मनः ऋषिभिर्परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः शब्दो नष्टुप्तथा देवो भगवान् देवकीसुतः अमृतं श्रुत्वो बीजं क्षत्रिर्देवकीनन्दनः विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यानं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णुमहामन्त्रस्य श्रीवेदव्यासो महर्षिः अनुष्टुप्छन्दः श्रीमहाविष्णुं परमात्मा श्रीमन्नारायणो देवता अमृतासो भगवान् गिरिजं देवकीनन्दनं दृष्टे शक्तिः उद्भवो शोभनो देवैः परमो मन्त्रः शङ्खचक्रं शार्ङ्गं नारायणं तत्राङ्गपाणिरक्षोभ्यं निशामासामवस्तानि विभक्तं आनन्दं परब्रह्मेति योनिः ऋतुसुरक्षणकारिणि निकटः श्रीविष्णुपैत्यानं श्रीमहाविष्णुपैत्यर्थे नमः श्रीयोगन्वन्नदेशे शुचिमणिविलसत्सैकतैः मोक्षाणां मायाकृपासनस्थं स्फटिकमणिनिभैः मोक्षितैर्मणिशिलाभ्यः शुभ्रैरभ्रैरदभ्रैर्परिकीर्तितैर्मोक्षितैर्मुक्तियुक्तपक्षैः आनन्दीनः पुनीयाहरणजनकदाक्षमुकुन्दः भूपादौ यस्य नाभिर्यदसुरनिलभ्यत्र सूर्यौ च नेत्रे कर्णावाचा शिरोद्यौ मुखमपि दहनो यस्य वाक्योऽयमद्भिः
रुक्मिणी सत्यभामाभ्यां सहितं